श्रीरामचन्द्रपरब्रह्मणे नमः श्रीमद्रामायणपारायणोपक्रमे येन अनुसन्धेयाः श्लोकाः आदौ श्रीमहागणपतिध्यानं शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् अगजानन पद्मार्कम् गजाननमहर्निशम् अनेकदम् तम् भक्तानाम् एकदन्तमुपा स्महे वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्यास्युस्तन्नमामि गजाननम् सरस्वतीप्रार्थना शारदा शारदां शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिम् क्रियात् या कुंदेन्दु तुषारहारधवुभ्रवस्वृता वीणावरदंडमंडितक श्वेतना या ब्रह्माच्युतशंकर प्रभृति देव सदा पूजिता सामां पातु सरस्वती भगवती निःशेषाड्याप दोर्युक्ता चतुर्भ मक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकम् पुस्तकम् चापरेण भासमाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखाम् वन्दे वाल्मीकिकोकिलम् वाल्मीकेर्मुनिसिंहस्य कवितावनचारिणः शृण्वन् रामकथानादं को न याति पराङ्गतिम् यः पिबन् सततं रामचरितामृतसागरम् अतृप्तस्तं मुनिं वन्दे प्राचेतसमकल्मषम् गोष्पदीकृतवाराशिम् मशकीकृतराक्षसम् वन्दे निलात्मजम् अञ्जनानन्दनं वीरं कपीशमक्षहन्तारम् वन्दे लङ्का भयङ्करम् उल्लङ्घ्य सिन्धोऽः सलिलम् सलिलम् यः जनकात्मजायाः आदाय तेनैव ददाह लङ्काम् नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननम् काञ्चनाद्रिकमनीय विग्रहम् भावयामि पवमाननन्दनम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि यः कर्णाञ्जलिसम्पुटैरहरहः सम्यक् पिबत्यादराद्वाल्मीकेर्वदनारविन्द गळितम् रामायणाख्यम् मधु जन्मव्याधिजरा विपत्तिमरणैरत्यन्त सोपद्रवम् संसारम् स विहाय गच्छति पुमान् विष्णोः पदं शाश्वतम् तदुपगतसमाससन्धियोगम् सममधुरोपनतार्थवाक्यबद्धम् रघुवरचरितम् मुनिप्रणीतम् दश शिरसश्च निशामयध्वम् वाल्मीकिगिरिसम्भूता रामसागरगामिनी पुनातिभुवनं पुण्या रामायणमहानदी श्लोकसारसमाकीर्णं सर्गकल्लोलसङ्कुलं काण्डग्राहमहामीनं वन्दे रामायणार्णवं वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदः प्राचेतसादासीत्साक्षाद्रामायणात्मना वैदेही सहित सुरद्रुमतले हईमे महामंडपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थित अग्रेवाचयति प्रभंजन सुब मुभ्य परं व्याख्या भरतादिभवृतम रामं भजे श्यामल वा भूमिसुता पश्चात सुमित्रासुतः शत्रुघ्नो भरत च सुग्रीवीषण युवरात्सुजाबवान्म्ये नील सरोजकोमलुचि राम भजेश्यामल नमोस्तु च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्र नमोस्त रुद्रेन्द्रयमेभ्यो नमोस्त चंद्राकमगणेभ्य